श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। 36வது ஸ்லோகம். புத்திரான் ரக்ஷேத் மகாலக்ஷ்மீः. पुत्रान् रक्षेत् महालक्ष्मीः। पुत्रान् रक्षेत् महालक्ष्मीः। भार्यां रक्षतु भैरवी। भार्यां रक्षतु भैरवी। भार्यां रक्षतु भैरवी। मार्गं क्षेमकरी रक्षेत्। मार्गं क्षेमगरी रक्षेत्। मार्गं क्षेमगरी रक्षेत्। विजया सर्वतस्थिता। विजया सर्वतस्थिता। विजया सर्वतस्थिता। पुत्रान् रक्षेत् महालक्ष्मीः। पुत्रान् रक्षेत् महालक्ष्मीः। पुत्रान् रक्षेत् महालक्ष्मीः। भार्यां रक्षतु भैरवी। भार्यां रक्षतु भैरवी। भार्यां रक्षतु भैरवी। मार्गं क्षेमकरी रक्षेत्। मार्गं क्षेमकरी रक्षेत्। मार्गं क्षेमकरी रक्षेत्। विजया सर्वतस्थिता। विजया सर्वतस्थिता। विजया सर्वतस्थिता। पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी। पुत्रान् रक्षेत् महालक्ष्मीर्भार्यां रक्षतु भैरवी। पुत्रान् रक्षेत् महालक्ष्मीर्भार्यां रक्षतु भैरवी। मार्गं क्षेमकरी रक्षेत्। विजया सर्वतस्थिता। मार्गं क्षेमकरी रक्षेत्। विजया सर्वतस्थिता। मार्गं क्षेमकरी रक्षेत्। विजया सर्वतस्थिता। पुत्रान् रक्षेत् महालक्ष्मीर्भार्यां रक्षतु भैरवी। पुत्रान् रक्षेत् महालक्ष्मीर्भार्यां रक्षतु भैरवी। पुत्रान् रक्षेत् महालक्ष्मीर्भार्यां रक्षतु भैरवी। मार्गं क्षेमकरी रक्षेत्। विजया सर्वतस्थिता। मार्गं क्षेमकरी रक्षेत्। विजया सर्वतस्थिता। मार्गं क्षेमकरी रक्षेत्। विजया सर्वतस्थिता। पुत्रान् रक्षेत् महालक्ष्मीर्भार्यां रक्षतु भैरवी। मार्गं क्षेमकरी रक्षेद्विजया सर्वतस्थिता। पुत्रान् रक्षेत् महालक्ष्मीर्भार्यां रक्षतु भैरवी। मार्गं क्षेमकरी रक्षेत्। विजया सर्वतस्थिता। पुत्रान् रक्षेत् महालक्ष्मीर्भार्यां रक्षतु भैरवी। मार्गं क्षेमकरी रक्षेत्। विजया सर्वतस्थिता। रक्षाहीनं तु यत्स्थानं। रक्षाहीनं तु यत्स्थानं। यत्स्थानं। रक्षाहीनं तु यत्स्थानं। वर्जितं कवचेन तु। वर्जितं कवचेन तु। वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवि। तत् सर्वं रक्ष मे देवि। तत् सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। जयन्ती पापनाशिनी। जयन्ती पापनाशिनी। रक्षाहीनं तु यत् स्थानं। रक्षाहीनं तु यत् स्थानं। रक्षाहीनं तु यत् स्थानं। वर्जितं कवचेन तु। वर्जितं कवचेन तु। वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवि। तत् सर्वं रक्ष मे देवि। तत् सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। जयन्ती पापनाशिनी। जयन्ती पापनाशिनी। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। तत् सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। तत् सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। तत् सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। तत् सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु। तत्सर्वं रक्ष मे देवि। जयन्ती पापनाशिनी। पदमेकं न गच्छेत्तु। पदमेकं न गच्छेत्तु। पदमेकं न गच्छेत्तु। यदीच्छेच्छुभमात्मनः। यदि चेच्छुभमात्मनः। यदि चेच्छुभमात्मनः। कवचेनावृतो नित्यम्। कवचेनावृतो नित्यम्। कवचेनावृतो नित्यम्। यत्र यत्राधिगच्छति। यत्र यत्राधिगच्छति। यत्र यत्राधिगच्छति। पदमेकं न गच्छेत्तु। पदमेकं न गच्छेत्तु। पदमेकं न गच्छेत्तु। यदीच्छेच्छुभमात्मनः। यदि चेत् शुभमात्मनः। यदि चेत् शुभमात्मनः। कवचेनावृतो नित्यम्। कवचेनावृतो नित्यं। कवचेनावृतो नित्यं। यत्र यत्राधिगच्छति। यत्र यत्राधिगच्छति। यत्र यत्राधिगच्छति। पदमेकं न गच्छेत्तु यदीच्छेच्छुभमात्मनः। पदमेकं न गच्छेत्तु यदि चेत् शुभमात्मनः। पदमेकं न गच्छेत्तु यदि चेत् शुभमात्मनः। कवचेनावृतो नित्यं यत्र यत्राधिगच्छति। कवचेनावृतो नित्यं यत्र यत्राधिगच्छति। कवचेनावृतो नित्यं यत्र यत्राधिगच्छति। இப்போ முழுக்க சொல்லணுமா இல்ல ரெண்டு பாதங்களா சொல்லணுமா? முழுக்கண்ணா. முழுக்க சொல்லணும். பதமேகம் ந கச்சேத்து யதீச்சேच्छுभमात्मनः கவச்சேனாவிருதோ நித்யம் யத்ர யத்ராதிகச்சதி. पदमेकं न गच्छेत्तु यदि चेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्राधिगच्छति। पदमेकं न गच्छेत्तु यदि चेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्राधिगच्छति। तत्र तत्रार्थलाभश्च। तत्र तत्रार्थलाभश्च। तत्र तत्रार्थलाभश्च। विजयः सार्वकामिकः। विजयः सार्वकामिकः। विजयः सार्वकामिकः। यं यं कामयते कामं। यं यं काममते कामं। यं यं काममते कामं। ஆஹா, காமயத்தேன்னு சொல்லுங்க. ஓ. இந்த இடத்துல எம் இந்த எம் எம் அப்படின்னு சொல்றோம் இல்லையா, இத வந்து ஆமாங்கண்ணா. அனுநாசிகமா சொல்லணும் சொல்லுவா. அதாவது மூக்கோட சேர்ந்த வாயால் சொல்லணும். எம் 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 காமய அப்படின்னு சொல்லுவா. ஓகே ஓகேண்ணா. ஓ சரிங்கண்ணா. அப்படி சொல்லி பழகிக்கலாம். திருத்தி எழுதிக்கிறேண்ணா. அப்படியே பண்ணிடுறேன். ஓகேண்ணா. நான் இப்ப அதை சொல்றேன். எம் எம் சொல்லுங்கண்ணா. எம் எம் காமயதே காமம். எம் எம் காமயதே காமம். எம் எம் காமயதே காமம். தம் தம் பிராப்னோதி நிச்சிதம். தம் தம் பிராப்னோதி நிச்சிதம். தம் தம் பிராப்னோதி நிச்சிதம். தத்ர தத்ரார்த்தலாபश्च. தத்ர தத்ரார்த்தலாபश्च. தத்ர தத்ரார்த்தலாபश्च. விஜயः சார்வகாமிகः. விஜயः சார்வகாமிகः. விஜயः சார்வகாமிகः. யं யं காமயதே காமம். யं யं காமயதே காமம். யं யं காமயதே காமம். தம் தம் பிராப்னோதி நிச்சிதம். தம் தம் பிராப்னோதி நிச்சிதம். தம் தம் பிராப்னோதி நிச்சிதம். தத்ர தத்ரார்த்தலாபश्च விஜயः சார்வகாமிகः. தத்ர தத்ரார்த்தலாபश्च விஜயः சார்வகாமிகः. தத்ர தத்ரார்த்தலாபश्च விஜயः சார்வகாமிகः. யं யं காமயதே காமம் தம் தம் பிராப்னோதி நிச்சிதம். யं யं காமமதே காமம் தம் தம் பிராப்னோதி நிச்சிதம். யं யं காமமதே காமம். யं யं காமயதே காமம் காமயதே. ஒரு நிமிஷம். யं யं காமயதே காமம். तं तं प्राप्नोति निश्चितम्। यं यं काममते कामं तं तं प्राप्नोति निश्चितम्। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यं कामयते कामं तं तं प्राप्नोति निश्चितम्। यं कामयते कामं तं तं प्राप्नोति निश्चितम्। यं कामयते कामं तं तं प्राप्नोति निश्चितम्। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यं कामयते कामं तं तं प्राप्नोति निश्चितम्। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यं कामयते कामं तं तं प्राप्नोति निश्चितम्। तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यं कामयते कामं तं तं प्राप्नोति निश्चितम्। परमैश्वर्यमतुलं। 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 प्राप्यते भूतले पुमान्। प्राप्यते भूतले पुमान्। प्राप्यते பிராப்சியதே அப்படின்னு இருக்கு. பிராப்சியதே பிராப்சியதே பிராப்சியதேன்னு வருது. ஆமாங்கண்ணா, பிராப்சியதே கரெக்டா? ஆமா ஆமா. ஓகே ஓகே, புஸ்தகத்துல அப்படிதான் போட்டிருக்கு, நான் தான் தப்பா சொல்லிட்டேன். பிராப்சியதே பூதலே புமான். பிராப்சியதே பூதலே புமான். நிர்பயோ ஜாயதே மர்த்யஹ. நிர்பயோ ஜாயதே மர்த்யஹ. நிர்பயோ ஜாயதே மர்த்யஹ. சங்கிராமேஷ்வபராஜிதஹ. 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 பரமைஸ்வர்யமதுலம். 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 பிராப்ஸ்யதே பூதலே புமான். பிராப்ஸ்யதே பூதலே புமான். பிராப்ஸ்யதே பூதலே புமான். நிர்பயோ ஜாயதே மர்த்யஹ. நிர்பயோ ஜாயதே மர்த்யஹ. நிர்பயோ ஜாயதே மர்த்யஹ. சங்கிராமேஷ்வபராஜிதஹ. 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 பரமைஸ்வர்யமதுலம் பிராப்ஸ்யதே பூதலே புமான். பரமைஸ்வர்யமதுலம் பிராப்ஸ்யதே பூதலே புமான். பரமைஸ்வர்யமதுலம் பிராப்ஸ்யதே பூதலே புமான். நிர்பயோ ஜாயதே மர்த்யஹ சங்கிராமேஷ்வபராஜிதஹ. நிர்பயோ ஜாயதே மர்த்யஹ சங்கிராமேஷ்வபராஜிதஹ. நிர்பயோ ஜாயதே மர்த்யஹ சங்கிராமேஷ்வபராஜிதஹ. பரமைஸ்வர்யமதுலம் பிராப்ஸ்யதே பூதலே புமான். பரமைஸ்வர்யமதுலம் பிராப்ஸ்யதே பூதலே புமான். பரமைஸ்வர்யமதுலம் பிராப்ஸ்யதே பூதலே புமான். நிர்பயோ ஜாயதே மர்த்யஹ. सङ्ग्रामेष्वपराजितः। निर्भयो जायते मर्त्यः सङ्ग्रामे वपराजितः। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। இந்த ஸ்லோகங்கள் நான் வரிசையா சொல்றேன். புத்ரான் ரக்ஷேன் மகாலக்ஷ்மீர் பார்யாம் ரக்ஷது பைரவி மார்க்கம் க்ஷேமகரி ரக்ஷேத் விஜயா சர்வதஸ்திதா ரக்ஷாஹீனம் து யத் ஸ்தானம் வர்ஜிதம் கவச்சேன து தத்சர்வம் ரக்ஷ மே தேவி ஜயந்தி பாபநாசினி பதமேகம் ந கச்சேத்து யதீச்சேच्छுभமாத்மனः கவச்சேனாவிருதோ நித்யம் யத்ர யத்ராதிகச்சதி தத்ர தத்ரார்த்தலாபश्च விஜயः சார்வகாமிகः யं யं காமயதே காமம் தம் தம் பிராப்னோதி நிश्चितं பரமைஸ்வர்யமதுலம் பிராப்ஸ்யதே பூதலே புமான் நிர்பயோ ஜாயதே மர்த்யः சங்கிராமேஷ்வபராஜிதः.